देवीनारायणीयं दशकं 22 कृष्णकथा। श्रियपतिर्गोमलमूत्रगन्धी न्यस्तप्रभो गोपकुले विषण्णः कृष्णाभिदो वत्सबकादिभीतो रुदन् सदा देवि निनाय बाल्यम्। हय्यङ्गवीनं मथितं पयश्च गोपीर्विलज्ज सततं ययाचे सा चाम्बया घोरसचैर्यचुञ्चुः उलूकले पाशवरेण बद्धः। वनेषु भीमा तपशुष्कगात्रो गाश्चारयन् कण्ठकवित्तपादः वन्याम्बुपायी फलमूलभक्षी दिने दिने ग्लानिमवाप कृष्णः। दैवेन मुक्तः स च गोपदास्यात् अक्रूरनीतो मथुरां प्रविष्टः कंसं निहत्यापि हताभिलाषः तत्रोग्रसेनस्य बभूव दासः। दृष्ट्वा जरासन्धचमूम्भयेन स बन्धुमित्रो मथुरां विहाय धावन् कथाञ्चित् बहुदुर्गमार्तः सद्वारकाद्वीपपुरं विवेश। स रुक्मिणीं जाम्बवतीं च भामां कन्यास्तथाद्यष्टसहस्रमन्याः समुद्वहन् सस्मितनर्मलापः क्रीडामृगोऽभूत् सततं वधूनाम्। सदस्युवृत्तिस्त्रिदिवाज्जहार भामानियुक्तसुरपारिजातं सत्या च तं गो वृषवत्सरोषं बद्ध्वा तरौ दुर्वचसाप्यषिञ्चत्। श्रीनारदायातिथये तया स दत्तोतमुक्तो मुनिना च नीतः ततस्तयास्मै कनकं प्रदाय पुनर्गृहीतस्त्रपयापमौनम्। सुतिगृहाद् भीष्मकजासुते स प्रद्युम्ननाम्नीश्वरिशम्बरेण हृतेशिशौनिर्मथिताभिमान उच्चैरुदं स्वां शरणं प्रपन्नः। पुत्रार्थिनीं जाम्बवतीमपुत्रां सतोषयिष्यन्नुपमन्युशिष्यः मुण्डी च चण्डी च शिवस्य शैले मन्त्रं जपन् घोरतपश्चकार। वरेण भर्गस्य दशात्मजान् सा प्रासूत सर्वा दयिताश्च शौरेः तथैव लब्ध्वा स सुतायुतानि सुखं न लेभे निजिकर्मदोषात्। शापादृशीनां धृतराष्ट्रपन्त्याः श्चान्योन्यवैरेण कृता हवेषु सर्वे हता हन्तकुलं यदूनां महत्प्रदग्धं वनमग्निनेव। व्यादेषु विद्धो भृतिमापकृष्णः कुशस्थली चाब्धिजलाप्लुताभूत् हाजह्रिरेदस्युभिरेण साष्टा वक्रस्य शापेन यदुस्त्रियश्च। एवं हरिकर्म फलान्यभुङ्क्त
न कोऽपि मुच्येत च कर्मबन्धात् दुःखं त्वभक्तस्य सुदुस्सहं स्यात् भक्तस्य ते तत् सुसहं भवेच्च जानास्यहं ते पदयोरभक्तो भक्तो नु किं वेत्ति न चैव जाने त्वं सर्वशक्ता कुरु मां सुशक्तं सर्वत्र भूयोऽपि शिवे नमस्ते श्रीमात्रे नमः।